श्रीशनैश्चररक्षास्तवः नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरोमे भास्करिः पातु फालं चायसुतोवतु कोटराक्षो पातु शिखिकण्ठनिभः घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दौ संवत्करः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरेर्नामबलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः इति श्रीशरेश्चररक्षास्तवः